स्वं तक्षं ज्वरार्लिमहे गातुं यज्ञाय गातुं यज्ञपते दैवी स्वस्त्रस्नग स्वस्तिर्मानुषेभ्यः पूर्वं जिगाद भेषजं सम्नो अस्ति दिव्यदे संददुष्पदे ॐ शान्ति शान्ति शान्तिः। ॐ सहस्रशीर्षापुरुषः सहस्राक्ष सहस्रपाद स भूमि विश्वदो वृत्वा अत्यधिष्ठदशाङ्गुलं पुरुषे वेदकं सर्वं यद्भूतं यक्ष भव्यम् उदाम्रदत्पस्केशानः यदन्नेनाधिरोहति एतावानस्य महिमा अधो जायागुश्च पुरुषः पादोश्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोदय पूर्वपुरुषः पादोशेहात्मवात्मनः ततो विश्वं व्यक्रामत् शासनानसने अभि तस्मात् विराट जायत विराजो अधिपुरुषः स जातो अत्यरिक्षत पक्षात् भूमि मतोपुरः यत्पुरुषेण हविषा देवायज्ञमदन्वत वसन्तो अस्यासीद्दाज्यम् ग्रीष्म यद्म शरत्कवि सप्तास्यासन् प्रदेह त्रिसप्त समित कृदाः देवा यज्ञम् तन्वानाः अपत्रन् पुरुषं पशुं तम् यज्ञम् परिगृह्य प्रोक्षन् पुरुषं जातमग्रदः तेन देवा यजन्त साध्या ऋषयश्चये तस्मात् यज्ञा सर्वगतः समृतं पृषद्दाज्यम् वसुगुंता गुंचक्रे वायव्यान् आरण्यान् ग्राम्याक्षये तस्मात् यज्ञा सर्वगतः रुचस्सामानि जज्ञरे चन्दागुंसि जज्ञरे तस्मात् यजुस्तस्माद् जायत तस्मादश्वा अजायत ये केचोपयात गावोः जज्ञरे तस्मात् तस्मात् जाता जावेह यत्पुरुषं यदधो कदिदाव्य कल्पयन् मुगं किमश्य कौ बाहु कावोरुपादावुच्छेदे प्राप्नोष्य मुखमासीत् बाहुराजन्यकृतः ऊरु तदस्य यत्पैषः वद्व्यागुं सूत्रो अजायत चंद्रमा मनुषो जातः सच्चो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्या आसीदन्तरिक्षं शिष्णौद्यौ समवर्तत वद्व्यां भूमित्यस्रोत्रात् तथा लोकाकुम् अकल्पयन् वेदाहमेदं पुरुषमहान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विसिद्ध्य धीरः नामानि कृत्वा अभिवदन् यदास्ते दादा पुरस्तात् यमुदाजहार शक्रप्रविद्वान् प्रतिशच्च दशरः तमेवं विद्वान् मृदेह भवति नान्यः पन्दा अयनाय विद्येते यज्ञेन यज्ञमेजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानः सच्चन्दे यत्र पूर्वे साध्याः सन्ति देवाः अद्य सम्बोध प्रतिवेरषाच्च विश्वकर्मण समवर्तदाति दश्य दष्टा विदधत् रूपमेधि तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेदं पुरुषमहान्तम् आदित्यवर्णं तमसः प्रस्ताद् तमेवं विद्वान् मृदेह भवति नान्यः पन्दा विद्येते अयनाय प्रजापतिसरदिगर्भे अन्धः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आदपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्वैवं ब्राह्मणो विद्यात् तस्य देवा अशन्वचे रेचदे लक्ष्मी च पतन्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्मिनौ व्याप्तम् इष्टं मनुष्याण अमुं मनुष्याण सर्वं मनुष्याण ॐ शान्ते शान्ते शान्तिः।